सिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय गै सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम् यः पठन्ति महात्माना तेषां भूयात् मङ्गलम् अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय गै सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम् यः पठन्ति महात्माना तेषां भूयात् मङ्गलम् अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय गै सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् सर्ववस्तूनां वाञ्छितार्थ
नित्विष्टार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम् यः पठन्ति महात्माना तेषां भूयात् मङ्गलम् अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम् यः पठन्ति महात्माना तेषां भूयात् मङ्गलम् अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः
महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम्। यः पठन्ति महात्माना तेषां भूयात् मङ्गलम्। अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय दयि। सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम्। यः पठन्ति महात्माना तेषां भूयात् मङ्गलम्। अपारकरुणासिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारणसखाय दयि। सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवञ्शटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे
जन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम्। यः पठन्ति महात्माना तेषां भूयात् मङ्गलम्। अपार करुणा सिन्धो निवारणपरानिमान् विदाराय हिरण्याक्ष विदारण सखाय गै। सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिणे सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवंशटकोपाख्यै मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छस्वीकृतमूर्तये निद्विस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुतायस्य श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तं लक्ष्मीनृहरिमङ्गलम्। यः पठन्ति महात्माना तेषां भूयात् मङ्गलम्। इति श्री लक्ष्मीनृसिंहमङ्गलं सम्पूर्णम्।